राक्षसा सिद्धसन्नाहस्ततस्ते चण्डविक्रमा तदा तहन्तमे बुच्छं निघ्नन्दकाष्ठमुष्टिभिः पतसय बहुभिः भासैर्यत्ये यन्त्रिदस्य राक्षसै न मे पीडा भवेत् काचित् दिदृशोर्नगरीं दिवा तदस्ते राक्षसासुरा भक्तं मामक निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागता तदोऽहं सुमहद्रूपं समीक्षिप्य पुनरात्मन विमोचयित्वा तं बद्धं प्रकृतिस्थः पुनः आयसं परिगं गृह्य दानि रक्षां श्रूय सुदयं ततस्तन्नगरद्वारं वेगनाप्लुतवानहं पुच्छेन्न च प्रदीप्तेन तां पुरीं साट्टगोपुरां तहां यः सम्भ्रान्तो युगान्ताग्निरिव प्रजः विनष्टा जानकी व्यक्तं न ह्यः दत्त प्रतृष्यते लङ्कायां कश्चिदुद्देशु सर्वापस्मीकृता पुरी तहता च मया लङ्कां तक्ता सीता न संशयः रामस्य हि महत्कार्यं मयेदं विदितं कृतम् इति शोकसमाविष्टश्चिन्तामहमुपागत अदाहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च तक्तेति विस्मयोदन्तभाक्षिणां ततो मे बुद्धिरुत्पन्ना श्रुत्वा दामत्पुदां